ನಮಸ್ಕಾರ ಬಂಧುಗಳೇ, ಇವತ್ತು ಗಣೇಶ ದೇವರ ಪ್ರಿಯ ದಿನ. ಏಕೆಂದರೆ ಇಂದು ಪುಷ್ಯಮಾಸದ ಚೌತಿ ತಿಥಿ ಮತ್ತು ಇಂದು ವರಿಯಾನ್ ಯೋಗವು ಇದೆ. ಈ ವಿಶೇಷ ಹಾಗೂ ಶಕ್ತಿಶಾಲಿ ದಿನ ನಾವು ಶ್ರೀ ಗಣೇಶ ದೇವರೇ ಹೇಳಿದ ಒಂದು ಶಕ್ತಿಶಾಲಿ ಗಣಪತಿ ಮಂತ್ರವನ್ನು ಪಾರಾಯಣ ಮಾಡಿದ್ದೇವೆ. ಈ ಮಂತ್ರವನ್ನು ಇಂದು ಬೆಳಿಗ್ಗೆ ಮತ್ತು ಸಾಯಂಕಾಲದ ಸಮಯದಲ್ಲಿ ತಲಾ 108 ಬಾರಿ ಪಾರಾಯಣ ಅಥವಾ ಶ್ರವಣ ಮಾಡಿದರೆ ಹಣಕಾಸಿನ ಎಲ್ಲ ಸಮಸ್ಯೆಗಳು ದೂರವಾಗುತ್ತವೆ, ಧಾನ್ಯ ಪ್ರಾಪ್ತಿಯಾಗುತ್ತದೆ, ಸಂಕಷ್ಟಗಳು ನಾಶವಾಗುತ್ತವೆ ಮತ್ತು ಮುಕ್ತಿಯೂ ಕೂಡ ದೊರೆಯುತ್ತದೆ. ಇಂದಿನ ಮನೆಮದ್ದು ಹೀಗಿದೆ. ಜ್ಞಾಪಕ ಶಕ್ತಿಯನ್ನು ಹೆಚ್ಚಿಸಿಕೊಳ್ಳಲು ಈ ಹಣ್ಣನ್ನು ಪ್ರತಿದಿನ ತಿನ್ನಿ. ಆ ಹಣ್ಣು ಸೇಬು ಹಣ್ಣು. ಸ್ಮರಣೆ ಶಕ್ತಿಯನ್ನು ಹೆಚ್ಚಿಸುವುದರ ಜೊತೆಗೆ ಈ ಹಣ್ಣು ಬಲವೃದ್ಧಿ ಮಾಡುತ್ತದೆ ಮತ್ತು ಹಲ್ಲುಗಳಿಗೂ ಕೂಡ ಪೋಷಣೆಯನ್ನು ಕೊಡುತ್ತದೆ. ಬಂಧುಗಳೇ, ನೀವು ಚಾನಲಿಗೆ ಹೊಸದಾಗಿ ಬಂದಿದ್ದರೆ ಚಾನಲನ್ನು ಸಬ್ಸ್ಕ್ರೈಬ್ ಮಾಡಿ, ಹತ್ತಿರ ಇರುವ ಬೆಲ್ ಬಟನ್ ಪ್ರೆಸ್ ಮಾಡಿ, ಆಲ್ ಅನ್ನುವ ಆಪ್ಷನನ್ನು ಸೆಲೆಕ್ಟ್ ಮಾಡಿ. ನೀವು ಸಬ್ಸ್ಕ್ರೈಬ್ ಮಾಡಿದರೆ ನಮಗೂ ಇನ್ನೂ ಹೆಚ್ಚು ವಿಡಿಯೋ ಮಾಡಲು ಸ್ಫೂರ್ತಿ ಸಿಗುತ್ತದೆ ಮತ್ತು ನಿಮಗೂ ನಮ್ಮ ಹೊಸ ವಿಡಿಯೋ ಅಪ್ಲೋಡ್ ಆದ ತಕ್ಷಣವೇ ಸಿಗುತ್ತದೆ. ಮಂತ್ರಶ್ರವಣ ಮಾಡುವಾಗ ಓಂ ಶ್ರೀ ಗಣೇಶಾಯ ನಮಃ ಎಂದು ಕಮೆಂಟ್ ಮಾಡಿ. ಬಂಧುಗಳೇ, ಮಂತ್ರ ಪಾರಾಯಣವನ್ನು ಶುರು ಮಾಡೋಣ. ಭುಕ್ತಿ ಮುಕ್ತಿ ಪ್ರದಂ ಚೈವ ಪುತ್ರ ಪೌತ್ರಾದಿಕಂ ತಥಾ ಧನಧಾನ್ಯಾದಿಕಂ ಸರ್ವಂ ಲಭತೆ ತೇನ ನಿಶ್ಚಿತಂ. ಭುಕ್ತಿ ಮುಕ್ತಿ ಪ್ರದಂ ಚೈವ ಪುತ್ರ ಪೌತ್ರಾದಿಕಂ ತಥಾ ಧನಧಾನ್ಯಾದಿಕಂ ಸರ್ವಂ ಲಭತೆ ತೇನ ನಿಶ್ಚಿತಂ. ಭುಕ್ತಿ ಮುಕ್ತಿ ಪ್ರದಂ ಚೈವ ಪುತ್ರ ಪೌತ್ರಾದಿಕಂ ತಥಾ ಧನಧಾನ್ಯಾದಿಕಂ ಸರ್ವಂ ಲಭತೆ ತೇನ ನಿಶ್ಚಿತಂ. ಭುಕ್ತಿ ಮುಕ್ತಿ ಪ್ರದಂ ಚೈವ ಪುತ್ರ ಪೌತ್ರಾದಿಕಂ ತಥಾ ಧನಧಾನ್ಯಾದಿಕಂ ಸರ್ವಂ ಲಭತೆ ತೇನ ನಿಶ್ಚಿತಂ. ಭುಕ್ತಿ ಮುಕ್ತಿ ಪ್ರದಂ ಚೈವ ಪುತ್ರ ಪೌತ್ರಾದಿಕಂ ತಥಾ ಧನಧಾನ್ಯಾದಿಕಂ ಸರ್ವಂ ಲಭತೆ ತೇನ ನಿಶ್ಚಿತಂ. ಭುಕ್ತಿ ಮುಕ್ತಿ ಪ್ರದಂ ಚೈವ ಪುತ್ರ ಪೌತ್ರಾದಿಕಂ ತಥಾ ಧನಧಾನ್ಯಾದಿಕಂ ಸರ್ವಂ ಲಭತೆ ತೇನ ನಿಶ್ಚಿತಂ. ಭುಕ್ತಿ ಮುಕ್ತಿ ಪ್ರದಂ ಚೈವ ಪುತ್ರ ಪೌತ್ರಾದಿಕಂ ತಥಾ ಧನಧಾನ್ಯಾದಿಕಂ ಸರ್ವಂ ಲಭತೆ ತೇನ ನಿಶ್ಚಿತಂ. ಭುಕ್ತಿ ಮುಕ್ತಿ ಪ್ರದಂ ಚೈವ ಪುತ್ರ ಪೌತ್ರಾದಿಕಂ ತಥಾ ಧನಧಾನ್ಯಾದಿಕಂ ಸರ್ವಂ ಲಭತೆ ತೇನ ನಿಶ್ಚಿತಂ. ಭುಕ್ತಿ ಮುಕ್ತಿ ಪ್ರದಂ ಚೈವ ಪುತ್ರ ಪೌತ್ರಾದಿಕಂ ತಥಾ ಧನಧಾನ್ಯಾದಿಕಂ ಸರ್ವಂ ಲಭತೆ ತೇನ ನಿಶ್ಚಿತಂ. ಭುಕ್ತಿ ಮುಕ್ತಿ ಪ್ರದಂ ಚೈವ ಪುತ್ರ ಪೌತ್ರಾದಿಕಂ ತಥಾ ಧನಧಾನ್ಯಾದಿಕಂ ಸರ್ವಂ ಲಭತೆ ತೇನ ನಿಶ್ಚಿತಂ. ಭುಕ್ತಿ ಮುಕ್ತಿ ಪ್ರದಂ ಚೈವ ಪುತ್ರ ಪೌತ್ರಾದಿಕಂ ತಥಾ ಧನಧಾನ್ಯಾದಿಕಂ ಸರ್ವಂ ಲಭತೆ ತೇನ ನಿಶ್ಚಿತಂ. ಭುಕ್ತಿ ಮುಕ್ತಿ ಪ್ರದಂ ಚೈವ ಪುತ್ರ ಪೌತ್ರಾದಿಕಂ ತಥಾ ಧನಧಾನ್ಯಾದಿಕಂ ಸರ್ವಂ ಲಭತೆ ತೇನ ನಿಶ್ಚಿತಂ. ಭುಕ್ತಿ ಮುಕ್ತಿ ಪ್ರದಂ ಚೈವ ಪುತ್ರ ಪೌತ್ರಾದಿಕಂ ತಥಾ ಧನಧಾನ್ಯಾದಿಕಂ ಸರ್ವಂ ಲಭತೆ ತೇನ ನಿಶ್ಚಿತಂ. ಭುಕ್ತಿ ಮುಕ್ತಿ ಪ್ರದಂ ಚೈವ ಪುತ್ರ ಪೌತ್ರಾದಿಕಂ ತಥಾ ಧನಧಾನ್ಯಾದಿಕಂ ಸರ್ವಂ ಲಭತೆ ತೇನ ನಿಶ್ಚಿತಂ. भुक्तिमुक्तिप्रदं चैव पुत्रपौत्रादिकं तथा धनधान्यादिकं सर्वं लभते तेन निश्चितम्। भुक्तिमुक्तिप्रदं चैव पुत्रपौत्रादिकं तथा धनधान्यादिकं सर्वं लभते तेन निश्चितम्। भुक्तिमुक्तिप्रदं चैव पुत्रपौत्रादिकं तथा धनधान्यादिकं सर्वं लभते तेन निश्चितम्। भुक्तिमुक्तिप्रदं चैव पुत्रपौत्रादिकं तथा धनधान्यादिकं सर्वं लभते तेन निश्चितम्। भुक्तिमुक्तिप्रदं चैव पुत्रपौत्रादिकं तथा धनधान्यादिकं सर्वं लभते तेन निश्चितम्। भुक्तिमुक्तिप्रदं चैव पुत्रपौत्रादिकं तथा धनधान्यादिकं सर्वं लभते तेन निश्चितम्। भुक्तिमुक्तिप्रदं चैव पुत्रपौत्रादिकं तथा धनधान्यादिकं सर्वं लभते तेन निश्चितम्। भुक्तिमुक्तिप्रदं चैव पुत्रपौत्रादिकं तथा धनधान्यादिकं सर्वं लभते तेन निश्चितम्। भुक्तिमुक्तिप्रदं चैव पुत्रपौत्रादिकं तथा धनधान्यादिकं सर्वं लभते तेन निश्चितम्। भुक्तिमुक्तिप्रदं चैव पुत्रपौत्रादिकं तथा धनधान्यादिकं सर्वं लभते तेन निश्चितम्। भुक्तिमुक्तिप्रदं चैव पुत्रपौत्रादिकं तथा धनधान्यादिकं सर्वं लभते तेन निश्चितम्। भुक्तिमुक्तिप्रदं चैव पुत्रपौत्रादिकं तथा धनधान्यादिकं सर्वं लभते तेन निश्चितम्। भुक्तिमुक्तिप्रदं चैव पुत्रपौत्रादिकं तथा धनधान्यादिकं सर्वं लभते तेन निश्चितम्। भुक्तिमुक्तिप्रदं चैव पुत्रपौत्रादिकं तथा धनधान्यादिकं सर्वं लभते तेन निश्चितम्। भुक्तिमुक्तिप्रदं चैव पुत्रपौत्रादिकं तथा धनधान्यादिकं सर्वं लभते तेन निश्चितम्। भुक्तिमुक्तिप्रदं चैव पुत्रपौत्रादिकं तथा धनधान्यादिकं सर्वं लभते तेन निश्चितम्। भुक्तिमुक्तिप्रदं चैव पुत्रपौत्रादिकं तथा धनधान्यादिकं सर्वं लभते तेन निश्चितम्। भुक्तिमुक्तिप्रदं चैव पुत्रपौत्रादिकं तथा धनधान्यादिकं सर्वं लभते तेन निश्चितम्। भुक्तिमुक्तिप्रदं चैव पुत्रपौत्रादिकं तथा धनधान्यादिकं सर्वं लभते तेन निश्चितम्। भुक्तिमुक्तिप्रदं चैव पुत्रपौत्रादिकं तथा धनधान्यादिकं सर्वं लभते तेन निश्चितम्। भुक्तिमुक्तिप्रदं चैव पुत्रपौत्रादिकं तथा धनधान्यादिकं सर्वं लभते तेन निश्चितम्। भुक्तिमुक्तिप्रदं चैव पुत्रपौत्रादिकं तथा धनधान्यादिकं सर्वं लभते तेन निश्चितम्। भुक्तिमुक्तिप्रदं चैव पुत्रपौत्रादिकं तथा धनधान्यादिकं सर्वं लभते तेन निश्चितम्। भुक्तिमुक्तिप्रदं चैव पुत्रपौत्रादिकं तथा धनधान्यादिकं सर्वं लभते तेन निश्चितम्। भुक्तिमुक्तिप्रदं चैव पुत्रपौत्रादिकं तथा धनधान्यादिकं सर्वं लभते तेन निश्चितम्। भुक्तिमुक्तिप्रदं चैव पुत्रपौत्रादिकं तथा धनधान्यादिकं सर्वं लभते तेन निश्चितम्। भुक्तिमुक्तिप्रदं चैव पुत्रपौत्रादिकं तथा धनधान्यादिकं सर्वं लभते तेन निश्चितम्। भुक्तिमुक्तिप्रदं चैव पुत्रपौत्रादिकं तथा धनधान्यादिकं सर्वं लभते तेन निश्चितम्। भुक्तिमुक्तिप्रदं चैव पुत्रपौत्रादिकं तथा धनधान्यादिकं सर्वं लभते तेन निश्चितम्। भुक्तिमुक्तिप्रदं चैव पुत्रपौत्रादिकं तथा धनधान्यादिकं सर्वं लभते तेन निश्चितम्। भुक्तिमुक्तिप्रदं चैव पुत्रपौत्रादिकं तथा धनधान्यादिकं सर्वं लभते तेन निश्चितम्। भुक्तिमुक्तिप्रदं चैव पुत्रपौत्रादिकं तथा धनधान्यादिकं सर्वं लभते तेन निश्चितम्। भुक्तिमुक्तिप्रदं चैव पुत्रपौत्रादिकं तथा धनधान्यादिकं सर्वं लभते तेन निश्चितम्। भुक्तिमुक्तिप्रदं चैव पुत्रपौत्रादिकं तथा धनधान्यादिकं सर्वं लभते तेन निश्चितम्। भुक्तिमुक्तिप्रदं चैव पुत्रपौत्रादिकं तथा धनधान्यादिकं सर्वं लभते तेन निश्चितम्। भुक्तिमुक्तिप्रदं चैव पुत्रपौत्रादिकं तथा धनधान्यादिकं सर्वं लभते तेन निश्चितम्। भुक्तिमुक्तिप्रदं चैव पुत्रपौत्रादिकं तथा धनधान्यादिकं सर्वं लभते तेन निश्चितम्। भुक्तिमुक्तिप्रदं चैव पुत्रपौत्रादिकं तथा धनधान्यादिकं सर्वं लभते तेन निश्चितम्। भुक्तिमुक्तिप्रदं चैव पुत्रपौत्रादिकं तथा धनधान्यादिकं सर्वं लभते तेन निश्चितम्। भुक्तिमुक्तिप्रदं चैव पुत्रपौत्रादिकं तथा धनधान्यादिकं सर्वं लभते तेन निश्चितम्। भुक्तिमुक्तिप्रदं चैव पुत्रपौत्रादिकं तथा धनधान्यादिकं सर्वं लभते तेन निश्चितम्। भुक्तिमुक्तिप्रदं चैव पुत्रपौत्रादिकं तथा धनधान्यादिकं सर्वं लभते तेन निश्चितम्। भुक्तिमुक्तिप्रदं चैव पुत्रपौत्रादिकं तथा धनधान्यादिकं सर्वं लभते तेन निश्चितम्। भुक्तिमुक्तिप्रदं चैव पुत्रपौत्रादिकं तथा धनधान्यादिकं सर्वं लभते तेन निश्चितम्। भुक्तिमुक्तिप्रदं चैव पुत्रपौत्रादिकं तथा धनधान्यादिकं सर्वं लभते तेन निश्चितम्। भुक्तिमुक्तिप्रदं चैव पुत्रपौत्रादिकं तथा धनधान्यादिकं सर्वं लभते तेन निश्चितम्। भुक्तिमुक्तिप्रदं चैव पुत्रपौत्रादिकं तथा धनधान्यादिकं सर्वं लभते तेन निश्चितम्। भुक्तिमुक्तिप्रदं चैव पुत्रपौत्रादिकं तथा धनधान्यादिकं सर्वं लभते तेन निश्चितम्। भुक्तिमुक्तिप्रदं चैव पुत्रपौत्रादिकं तथा धनधान्यादिकं सर्वं लभते तेन निश्चितम्। भुक्तिमुक्तिप्रदं चैव पुत्रपौत्रादिकं तथा धनधान्यादिकं सर्वं लभते तेन निश्चितम्। भुक्तिमुक्तिप्रदं चैव पुत्रपौत्रादिकं तथा धनधान्यादिकं सर्वं लभते तेन निश्चितम्। भुक्तिमुक्तिप्रदं चैव पुत्रपौत्रादिकं तथा धनधान्यादिकं सर्वं लभते तेन निश्चितम्। भुक्तिमुक्तिप्रदं चैव पुत्रपौत्रादिकं तथा धनधान्यादिकं सर्वं लभते तेन निश्चितम्। भुक्तिमुक्तिप्रदं चैव पुत्रपौत्रादिकं तथा धनधान्यादिकं सर्वं लभते तेन निश्चितम्। भुक्तिमुक्तिप्रदं चैव पुत्रपौत्रादिकं तथा धनधान्यादिकं सर्वं लभते तेन निश्चितम्। भुक्तिमुक्तिप्रदं चैव पुत्रपौत्रादिकं तथा धनधान्यादिकं सर्वं लभते तेन निश्चितम्। भुक्तिमुक्तिप्रदं चैव पुत्रपौत्रादिकं तथा धनधान्यादिकं सर्वं लभते तेन निश्चितम्। भुक्तिमुक्तिप्रदं चैव पुत्रपौत्रादिकं तथा धनधान्यादिकं सर्वं लभते तेन निश्चितम्। भुक्तिमुक्तिप्रदं चैव पुत्रपौत्रादिकं तथा धनधान्यादिकं सर्वं लभते तेन निश्चितम्। भुक्तिमुक्तिप्रदं चैव पुत्रपौत्रादिकं तथा धनधान्यादिकं सर्वं लभते तेन निश्चितम्। भुक्तिमुक्तिप्रदं चैव पुत्रपौत्रादिकं तथा धनधान्यादिकं सर्वं लभते तेन निश्चितम्। भुक्तिमुक्तिप्रदं चैव पुत्रपौत्रादिकं तथा धनधान्यादिकं सर्वं लभते तेन निश्चितम्। भुक्तिमुक्तिप्रदं चैव पुत्रपौत्रादिकं तथा धनधान्यादिकं सर्वं लभते तेन निश्चितम्। भुक्तिमुक्तिप्रदं चैव पुत्रपौत्रादिकं तथा धनधान्यादिकं सर्वं लभते तेन निश्चितम्। भुक्तिमुक्तिप्रदं चैव पुत्रपौत्रादिकं तथा धनधान्यादिकं सर्वं लभते तेन निश्चितम्। भुक्तिमुक्तिप्रदं चैव पुत्रपौत्रादिकं तथा धनधान्यादिकं सर्वं लभते तेन निश्चितम्। भुक्तिमुक्तिप्रदं चैव पुत्रपौत्रादिकं तथा धनधान्यादिकं सर्वं लभते तेन निश्चितम्। भुक्तिमुक्तिप्रदं चैव पुत्रपौत्रादिकं तथा धनधान्यादिकं सर्वं लभते तेन निश्चितम्। भुक्तिमुक्तिप्रदं चैव पुत्रपौत्रादिकं तथा धनधान्यादिकं सर्वं लभते तेन निश्चितम्। भुक्तिमुक्तिप्रदं चैव पुत्रपौत्रादिकं तथा धनधान्यादिकं सर्वं लभते तेन निश्चितम्। भुक्तिमुक्तिप्रदं चैव पुत्रपौत्रादिकं तथा धनधान्यादिकं सर्वं लभते तेन निश्चितम्। भुक्तिमुक्तिप्रदं चैव पुत्रपौत्रादिकं तथा धनधान्यादिकं सर्वं लभते तेन निश्चितम्। भुक्तिमुक्तिप्रदं चैव पुत्रपौत्रादिकं तथा धनधान्यादिकं सर्वं लभते तेन निश्चितम्। भुक्तिमुक्तिप्रदं चैव पुत्रपौत्रादिकं तथा धनधान्यादिकं सर्वं लभते तेन निश्चितम्। भुक्तिमुक्तिप्रदं चैव पुत्रपौत्रादिकं तथा धनधान्यादिकं सर्वं लभते तेन निश्चितम्। भुक्तिमुक्तिप्रदं चैव पुत्रपौत्रादिकं तथा धनधान्यादिकं सर्वं लभते तेन निश्चितम्। भुक्तिमुक्तिप्रदं चैव पुत्रपौत्रादिकं तथा धनधान्यादिकं सर्वं लभते तेन निश्चितम्। भुक्तिमुक्तिप्रदं चैव पुत्रपौत्रादिकं तथा धनधान्यादिकं सर्वं लभते तेन निश्चितम्। भुक्तिमुक्तिप्रदं चैव पुत्रपौत्रादिकं तथा धनधान्यादिकं सर्वं लभते तेन निश्चितम्। भुक्तिमुक्तिप्रदं चैव पुत्रपौत्रादिकं तथा धनधान्यादिकं सर्वं लभते तेन निश्चितम्। भुक्तिमुक्तिप्रदं चैव पुत्रपौत्रादिकं तथा धनधान्यादिकं सर्वं लभते तेन निश्चितम्। भुक्तिमुक्तिप्रदं चैव पुत्रपौत्रादिकं तथा धनधान्यादिकं सर्वं लभते तेन निश्चितम्। भुक्तिमुक्तिप्रदं चैव पुत्रपौत्रादिकं तथा धनधान्यादिकं सर्वं लभते तेन निश्चितम्। भुक्तिमुक्तिप्रदं चैव पुत्रपौत्रादिकं तथा धनधान्यादिकं सर्वं लभते तेन निश्चितम्। भुक्तिमुक्तिप्रदं चैव पुत्रपौत्रादिकं तथा धनधान्यादिकं सर्वं लभते तेन निश्चितम्। भुक्तिमुक्तिप्रदं चैव पुत्रपौत्रादिकं तथा धनधान्यादिकं सर्वं लभते तेन निश्चितम्। भुक्तिमुक्तिप्रदं चैव पुत्रपौत्रादिकं तथा धनधान्यादिकं सर्वं लभते तेन निश्चितम्। भुक्तिमुक्तिप्रदं चैव पुत्रपौत्रादिकं तथा धनधान्यादिकं सर्वं लभते तेन निश्चितम्। भुक्तिमुक्तिप्रदं चैव पुत्रपौत्रादिकं तथा धनधान्यादिकं सर्वं लभते तेन निश्चितम्। भुक्तिमुक्तिप्रदं चैव पुत्रपौत्रादिकं तथा धनधान्यादिकं सर्वं लभते तेन निश्चितम्। भुक्तिमुक्तिप्रदं चैव पुत्रपौत्रादिकं तथा धनधान्यादिकं सर्वं लभते तेन निश्चितम्। भुक्तिमुक्तिप्रदं चैव पुत्रपौत्रादिकं तथा धनधान्यादिकं सर्वं लभते तेन निश्चितम्। भुक्तिमुक्तिप्रदं चैव पुत्रपौत्रादिकं तथा धनधान्यादिकं सर्वं लभते तेन निश्चितम्। भुक्तिमुक्तिप्रदं चैव पुत्रपौत्रादिकं तथा धनधान्यादिकं सर्वं लभते तेन निश्चितम्।